తెలుగు వీడియోస్ కి స్వాగతం ఓం శివాయ విష్ణురూపాయ శివరూపాయ విష్ణవే నమ సుందరకాండలోని శ్లోకాల మహిమను వెయ్యి నాలుకలు కలిగిన ఆదిశేషుని వల్ల కూడా వివరించడం ఉమా ఉమాసంహితంలో సాక్షాత్తు పరమేశ్వరుడు చెప్పారు సుందరకాండను పారాయణం చేస్తే అనుకున్న కార్యాలు దిగ్విజయంగా పూర్తవుతాయి దీర్ఘకాలిక వ్యాధులు తొలగిపోతాయి వివాహ అడ్డంగులు తొలగిపోతాయి ధనలాభం చేకూరి ఉద్యోగ ప్రాప్తి కూడా కలుగుతుంది సుందరకాండ పారాయణతో నవగ్రహ దోషాలు తొలగిపోయి ఏలినాడు శని దోషం కూడా తొలగిపోతుంది శని ఏలినాడు శని జరుగుతున్న జాతకులు సుందరకాండం చదవటం ద్వారా శని బాధలు తొలగించుకోవచ్చు అయితే పండితులు కొన్ని సర్గల పారాయణ చేస్తే ప్రత్యేకమైనటువంటి ఫలితాలు కలుగుతాయని చెప్పడం జరిగింది సుందరకాండలోని ఈ ఇరవై ఏడవ సర్గ పారాయణ చేస్తే రాబోయే దుష్టపరిణామాలు తొలగిపోతాయి అంతేకాక ఎన్నాళ్ళ నుంచో ఆగిపోయిన పనులు వెంటనే జరుగుతాయి इत्युक्ताः सीतया घोरा राक्षसस्य क्रोधमूर्छिता काश्चिज्जग्मुस्तदाख्यातुम् रावणस्य तरस्विनः ततः सीतामुपागम्यः राक्षस्यो घोरदर्शनाः पुनः परुषपेकार्धम् अनर्थार्धमधा ब्रुवन् तवानार्ये सीते पापविनिश्चये राक्षस्यो भक्षयिष्यन्ति मां सुखम् सीतां ताभिरणार्याभि दृष्ट्वा सन्तर्जितां तदा राक्षसी त्रिजटा वृद्धा सेनावाक्यमब्रवीत् आत्मानम् खादता नार्या न सीतां भक्षयिष्यतः जनकस्य सुतामिष्टाम् स्नुषां दर्शधरश्च च स्वप्नो ह्यद्य मया दृष्टो दारुणो रोमहर्षणः राक्षसा नामभाय जयाय च एवमुक्त्वा त्रिजटया राक्षस्य क्रोधमूर्छिता सर्वा एवाभ्रुवन्भीता त्रिजटाम् तामिदम् वचः हदयस्व त्वया दृष्टः स्वप्नोऽयम् कीदृशो निशिः तासाम् श्रुत्वा तु वचनम् राक्षसीनाम् मुखाच्युतम् वाचवचनम् काले त्रिजटा स्वप्नसंश्रितम् गजदन्तमयीम् दिव्याम् शिबिकामन्तरिक्षगाम् युक्तां हंससहस्रेण स्वयमास्थाय राघवः शुक्लमाल्याम्बरधरो लक्ष्मणेन सहागतः स्वप्ने चाद्यमया दृष्टा सीता शुक्लाम्बरावृताः सागरेण परिक्षिप्तम् श्वेतम् पर्वतमास्थिताः रामेना सङ्गता सीता भास्करेण प्रभायध రాఘవశ్చ మయా దృష్ట చతుర్దంతం మహాగజం శైల మహాగజ ఆరుఢశైలసా చచారసహలక్ష్మణ తతస్త నరశాళ దీప్యమానౌ స్వదేశ శుక్లమాళ్యాంబరధర జనకీం పర్యుపస్థిత తతస్త నగస్ హ్యాశస్త దిన భర్ పరిగృహత్య జానకీస్కందమాశ్రిత భర్తురంకా సముత్పత్తి तदह कमललोचना ह, चंद्र सूर्यो मयाद्रिष्टा पाणिना परिमार जति तदस्ताभ्याम कुमाराभ्याम आस्तित्यस्य गजो तमा सीतायचा विशालाक्षा लंकाया ऊपरिस्थितः पांडुरार्शभयुक्तैना रधे स्वयं इहोपयातः काकुत्सा सीताया सह सहभार्ययः लक्ष्मणेन सह ब्राह्मण सीताया सह वीर्यवान् आरुह्य पुष्पकम् दिव्यम् विमानम् सूर्यसन्निभम् उत्तराम् दिशमालोक्य जगामपुरुषोत्तमः एवं स्वप्ने मया दृष्टो रामो विष्णुपराक्रमः लक्ष्मणेन सह भ्रात्रा सीतया सह भार्यया न हि रामो महातेजा शक्यो जेतुं सुरासुरैः राक्षसैर्वापि चान्यैरा स्वर्गपापजनैरिवह रावणश्च मया दृष्टः क्षितौ तैलसमुक्षितः रक्तवासापिबन्मत्तः करवीरकृतस्रजसः विमानात्पुष्पकादद्य रावणः पतितो भुविः कृष्यमाणः स्त्रिया दृष्टो मुण्डकृष्णाम्बरः पुनः रथेन खरयुक्तेन रक्तमाल्यानुलेपनः पिबंस्तैलम् हसन् भ्रान्तचित्ताकुलेन्द्रियः गर्धभेन ययौ शीघ्रं दक्षिणाम् दिशमास्थितः पुनरेव मया दृष्टो रावणो राक्षसेश्वरः पतितो वाक्षिरा भूमौ गर्धभाद्भयमोहितः सोत्थाय सम्भ्रान्तो भयार्तो मदविह्वलः उन्मत्त इव दिग्वासा दुर्वाक्यम् प्रलपन् बहुः दुर्गन्धम् दुःसहम् घोरम् तिमिरम् नरकोपमम् मलपङ्कम् प्रविश्यासु मग्नस्तत्र सवावनः प्रस्थितो दक्षिणामाशाम् प्रविष्टो कर्दमम् ह्रदम् कण्ठे भद्वा दशग्रीवम् प्रमदा रक्तवासिनीः काली कर्दमलिप्ताङ्गी दिशम् यां याम् एवम् तत्र मया दृष्टः कुम्भकर्णो निशाचरः रावणस्य सुताः सर्वे दृष्टास्तैलसमुक्षिताः वराहेन दशग्रीवा श्रींसुमारेण चेञ्जदृत् पृष्टेन कुम्भकर्णश्च ప్రయాతో దక్షిణం దిశం ఏకస్తృష్టేత విభీషణ శుక్లమాళ్యాంబర శుక్లగంధానులేపన శంఖుందని నిర్ఘోషైర్ నృతీతరలం ఆరుహ్య శైలసంకాశం మేఘస్తనితనిస్వనం చతుర్దంతం గజం దివ్యం ఆస్ త్రీషణ చతుర్భి సచివై సార్ధం వైహాయ సముపస్థిర సమాజ్చో गीतवादित्रणिस्वनः पिबतां रक्तमाल्यानां रक्षसां रक्तवाससां लङ्कां चेयं पुरी रम्या सवाजिरथकुञ्जराः सागरे पतिता दृष्टा भग्नगोपुरतोरणाः लङ्का दृष्टा मया स्वप्ने रावणेनाभिरक्षिताः दग्ध रामस्य दूतेन वानरेण तरस्विनाः पीत्वा तैलं प्रणृत्ताश्च प्रहसन्त्यो महास्वनाः लङ्कायां भस्मरूक्षायां प्रविष्टा राक्षसस्त्रियः कुम्भकर्णादयश्चेमे सर्वे राक्षसपुङ्गवाः रक्तं निवसनं गृह्य प्रविष्टा गोमय ह्रदे अपघचतः नस्यध्वं सीतामापसराघवः घातयेत्परमामर्षि सर्वैः सार्धं हि राक्षसैः भार्यां वनवासमनुव्रताम् भर्त्सितां तर्जितां वापि नानुमंस्यति राघवः तदलङ्क्रूरवाक्वैर्वः सान्त्वमेवाभिधीयताम् अभियाचाम वैदेही मे रोचते तद्धिमरोचते यस्यामेवंविधः स्वप्नो दुःखितायां प्रदृश्यते सा दुःखैर्विविधैर्मुक्ता प्रियप्राप्नोत्यनुत्तमं भर्सितामपि याचध्वं राक्षस्य किं विवक्षयाः राघवाद्धिभयङ्घोरं राक्षसानामुपस्थितम् प्रणिपातप्रसन्ना हि मैथिलीजनकात्मजा अलमेषा परित्रातुम् राक्षस्यो महतो भयात् अपि चास्या विशालाक्षा न किञ्चिदुपलक्षये विरूपमपि चाङ्गेषु सुसूक्ष्ममपि लक्षणम् छाया वैगुण्यमात्रम् तु शङ्के दुःखमुपस्थितम् अदुःकार्हमिमाम् देवीम् वैहायसमुपस्थिताम् अर्धसिद्धिं तु द्वैदेह्या पश्याम्यमहमुपस्थिताम् राक्षसेन्द्रविनाशं च विजयं राघवस्य च निमित्तभूतमेतत्तु श्रोतुमस्यामहत्प्रियं दृश्यते च स्फुरच्छक्षुः पद्मपत्रमिवायतम् ईषच्च हृतो वा स्या दक्षिणायाह्य दक्षिणः अकस्मादेव वैदह्याबाहुरेकप्रकम्पते करेऽनुहस्तप्रतिमसव्यच्छोरुणुत्तमः वेपमानसूचयति राघवं पुरतस्थितम् पक्षी च शाखानिलयः प्रविष्ट पुनः पुनश्चोत्तमसान्त्ववादी सुस्वागतं वाचमुदीरयानं पुनः पुनश्चोदयतीव हृष्टः ततः सा ह्रीमती बाला भर्तृसन्देशहर्षिताः परितुष्टा प्रियङ्कृत्वा प्रशंशंसमहाकपिम् इत्यार्षे श्रीमद्रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे సప్తవింశ సర్గ సంపూర్ణం మీకు ఈ వీడియో నచ్చినట్లయితే మరిన్ని వీడియోలకై మా ఛానల్ డైలీ తెలుగు వీడియోస్కి సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్ క్లిక్ చేయండి దీనివల్ల మేము విడుదల చేసే అన్ని వీడియోల నోటిఫికేషన్ మీకు వస్తుంది మేము ఈ మధ్యనే విడుదల చేసిన మహాకాళీ స్తోత్రం వీడియోను కూడా చూడండి మరొక వీడియోలో మరికొన్ని ఆసక్తికరమైన విషయాల గురించి తెలుసుకుందాం థ్యాంక్స్ ఫర్ వాచింగ్